चराचरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्ड।